ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षर्यपिर्यजत्राः स्थिरैरङ्गैः तुष्टवां स्वस्तिनो मयि विषेम देव इदं यदायुः स्वस्ति न इन्द्रो वृत्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षर्यो हरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्तिः शान्तिः शान्तिः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमतिमेव केवलं गर्दासि त्वमेव केवलं दर्दासि त्वमेव केवलम् अर्धासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं हृदं वश्मि सत्यं वश्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् वाणिचारमविशिष्यम् अवपश्चाताद् अवपुरस्ताद् अवदक्षिणाताद् अवचोर्ध्वाताद् अवादराताद् सर्वतो मां पाहि पाहि समन्ताद् त्वं वामयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः ॐ सच्चिदानन्दादियोऽसि प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयसि सर्वं जगतं दत्तो जायते सर्वं जगतं दत्ततिष्ठते सर्वं जगतं त्वयि लगमेषति सर्वं जगतं त्वयि प्रत्ययति त्वं भूमिरापो नलो निलोणवः त्वं चत्वारि वापदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारासितोऽसि नित्यं त्वं शक्तित्रयात्मा मां योगिनो ध्यायन्ति नित्यां त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्त्वं गणादिं पूर्वमुच्चारिवर्णादिं तदनन्तरम् अनुस्वारपरतरः हर्तेन्दुरसितं तारेनुरतम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारुमध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादसन्तानं सपुंजिता सन्तिः सैषा गणेशविद्यां कणः ऋषिगे नित्यगायत्री दन्दः गणपतिर्देवता ॐ गं गं गणपतये नमः।